विज्ञानम् ब्रह्मेति व्यजानात् विज्ञानाध्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानम् प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् वितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोदप्युता सतपस्तत्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दम् प्रयन्त्यभिसंविशन्तीति सैषा भार्गवीवारुणी विद्या परमेव्योमन्प्रतिष्ठिता य एवम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्ननिन्द्यात् तद्व्रताम् प्राणो वा अन्नम् शरीरमन्नादम् प्राणे शरीरम् प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः तदेतदह्नमह्ने प्रतिष्ठितम् स य एतदह्नमह्ने प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् वीर्या अन्नपरिचक्षीता तद्व्रताम् आपो वा अन्नम् ज्योतिरन्नादम् अप्सज्योतिः प्रतिष्ठिताम् ज्योतिष्यावप्रतिष्ठिताः तदेतदन्नमह्ने प्रतिष्ठिताम् स य एतदन्नमह्ने प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नम् बहुकुर्वीत तद्व्रताम् पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमह्ने प्रतिष्ठिताम् स य एतदन्नमह्ने प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चनवसतौ प्रत्याचक्षीत तद्व्रताम् तस्माद्ययागयाय विधया भक्वन्नम् प्राप्नुयात् अराभ्यस्मान्नमित्याचक्षते एतद्वै मुखतोऽन्नगुम् राद्धाम् मुखतोऽस्मान्नगुम् राध्यते एतद्वै मध्यतोऽन्नगुम् राद्धाम् मध्यतोऽस्मान्नगुम् राध्यते एतद्वा अन्ततोऽन्नगुम् राद्धाम् अन्ततोऽस्मान्नगुम् राध्यते य एवम् वेद क्षेम इति वाची योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषीः समाज्ञाः अर्थदैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मण इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत
ब्रह्मवान् भवति तद्ब्रह्मणः परिमरैत्युपासीत पर्येनं म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रियाः भ्रातृव्याः यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवं विद् अस्माल्लोकात् प्रेत्य एदमन्नमयमात्मानमुपसङ्क्रम्य एदं प्राणमयमात्मानमुपसङ्क्रम्य एदं मनोमयमात्मानमुपसङ्क्रम्य एदं विज्ञानमयमात्मानमुपसङ्क्रम्य एदमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्येकामरूप्य न सञ्चरन् एतत्सामगायन्नास्ते हा अहमन्नमहमन्नमहमन्नम् अहमन्नादो ओहमन्नादो ओहमन्नादः अहर्ग्यश्लोककृते अहमस्मि प्रथमजानदास्य पूर्वं देवेभ्यो अमृतस्य न भाली यो मा ददाति सैदेव मा अहमन्नमन्नमदन्तमा अहं विश्वं भुवनमभ्यभवा सुवर्णज्योतिः य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 शन्नो वातः पवतां वातरिश्वाधन्नस्तपतु सूर्यः अहानिशं भवन्तु नश्वगं रात्रि प्रतिधीयता समुषा नो विच्छतु समादित्य उदेतुनः शिवानः शन्तमा भवतु मृळीका सरस्वती मा देव्यो मधन्द्रिः इडायैवास्तु शिवास्तु मध्वास्तु भूयात्ममावास्तु क्षिस्मय्यवास्तु सुभूयाद्योऽस्मान् वेट्टियं च वयं विस्मः प्रतिष्ठाधिप्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाच्छिस्मय्य प्रतिष्ठः सुभूयाद्योऽस्मान् वेट्टियं च वयं विस्मः आवादवाहि भेषजामिवाहि यद्रवः त्वं विश्वभेषजो देवानां दूतयीयसे द्वाविमौ वादौ वाद आगन्धोरापरावदः दर्घं मे अन्य आवादुपरान्यो वादयद्रवः यदतो वादते गृहे मृतस्य निधिनिधः ततो नो देहि जीवसे ततो नो देहि भेषजाम् ततो नो महावादु भेषजाम् शम्भोर्मयो भोर्नो हृदे प्रणायोगुं शिकार्यते इन्द्रस्य गृहोचितं वा प्रपद्ये सगुस्सास्वः सह यन्मे अस्तिरेण भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तां देवतां प्रपद्ये स्मानमाखनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं उर्वन्तरं बृहदग्नयः पर्वताश्रयया वादस्वस्त्या स्वस्तिमानन्दया स्वस्त्या स्वस्तिमानधानी
प्राणापानो मृत्योर्मापादं प्राणापानो मामादिष्टं मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु विभिः परिपालमस्माभिर्विना सौभगेभिः अन्नो मित्रो वरुणो मामहं दामदिभिः सिन्धु पृथिवी उदद्यो कयानश्चित्त आभवतु वृद्धः सखा कया सुजिष्ठया वृता कस्वादद्यो मदानां मगुंहित्वा मत्सदं वदः दृढायुधानुदेवसु अभिजुनः सखीनामभिता चरित्रेणाम् सदम्भवास्योतिभिः पयस्सु वर्णामुपथे दुरिन्द्रम् प्रियमेधार्षयो नाथमानाः अमध्वान्तमोर्निः मूर्धिरक्षुर्ममुग्ध्यस्व निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः ईशानावार्याणाक्षयन्तीश्चर्षणीनाम् अपोयाजामि भेषजाम् सुमित्रान आपोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् देह्यम् च वयम् विस्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय जघ्रसे यो वश्यवतमोरसर्पस्य भार्यते हनः उषदीरिव मातरः तस्मारङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचकं शमयतु अन्तरिक्षकं शान्तं तद्वायुना शान्तानन्मे शान्तकं शुचकं शमयतु यौ शान्ता साधित्येन शान्ता सामे शान्ता शुचकं शमयतु पृथिवी शान्तिरन्तरिक्षकं शान्तिर्द्यौ शान्तिर्विषः शान्तिरवादिशः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राः शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहं शान्त्या सर्वशान्त्या मह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्रीर्तप्रीर्तजतिर्तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तु मनोत्तिष्ठन्तु मामाविश्रीर्तप्रीर्तजतिर्तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामादिषुः उदायुषाद्वायुषो दोषधीनागं रथेनोत्पर्जन्यस्य सुष्मेनोदस्थामृतागं ननो तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतकं शृणवाम शरदः शतं प्रभ्रवाम शरदः शतमजीदास्याम शरदः शतं जोग्रसूर्यं दृशे यौदगान्महतोर्नभाद्विभ्राजमानस्य हिरस्य मध्यात् समावृभो लोहिताक्षः सूर्योऽपि पश्चिन्मनसा पुनातु ब्रह्मणश्चोदन्यधि ब्रह्मण आनीस्थो ब्रह्मण आवपनमधिधारिणेयं पृथिवी ब्रह्मणा महीधारितमेनेन दिवदन्तरिक्षं दिवन्दाधार पृथिवीकं सदेवाय्यदहं वेद तदहं धारयामि मेधामनीषेमाभिषदागं समीचीभूतस्य भव्यस्यावरुध्ये सर्वमायुधयानि आधिर्गीर्भिर्यततो नवो नमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महिगोत्रानुजासि भूयिर्नभाजो धरेष्यामः
ब्रह्म प्रावादिष्मतन्नो मासीत् ॐ शान्ति शान्ति शान्तिः மிக்க மகிழ்ச்சி, மிக்க நன்றி. மிக சிறப்பாக பிரம்மஸ்ரீ கார்த்திகேய கணபாடிகள் அவர்கள் சிதம்பரம், பிரம்மஸ்ரீ விக்னேஸ்வர ராஜா கணபாடிகள் அவர்கள் பாகநேரி, பிரம்மஸ்ரீ ஹரிஹர கணபாடிகள் காளையார் கோவில், பிரம்மஸ்ரீ சாய் சங்கர கணபாடிகள் கல்லடை குறிச்சி, பிரம்மஸ்ரீ குரு வைத்தியநாத கணபாடிகள் சென்னை, பிரம்மஸ்ரீ சுந்தரராம கணபாடிகள் சென்னை ஆகியோர் மிக சிறப்பாக வேத கோஷத்தை நிகழ்த்தி இந்த அரங்கத்தை மேலும் புனிதப்படுத்தி இருக்கிறார்கள். அவர்களுக்கு சிவஸ்ரீ அண்ணா இணையதளம் சார்பாக மனமார்ந்த நன்றிகளை தெரிவித்து மகிழ்கின்றோம்.